श्रीसूर्यसहस्रनामस्तोत्रम् शतानीक उवाच। नाम्नां सहस्रं सवितुश्रोतुमिच्छामि हे द्विज। येन ते दर्शनं यातः साक्षाद्देवो दिवाकरः। सर्वमङ्गलमङ्गल्यं सर्वपापप्रणाशनं स्तोत्रमेतन्महापुण्यं सर्वोपद्रवनाशनम्। न तदस्ति भयं किंचित् यदनेन न नश्यति। ज्वराद्यैर्मुच्यते राजन् स्तोत्रेऽस्मिन् पठिते नरः। अन्ये च रोगाः शाम्यन्ति पठत शृण्वतस्तथा। सम्पद्यन्ते यथा कामाः सर्व एव यथेप्सिताः। य एतदातितः श्रुत्वा सङ्ग्रामं प्रविशेन्नरः स जित्वा समरे शत्रूनभ्येति गृहमक्षतः। वन्ध्यानां पुत्रजननं भीतानां भयनाशनं भूतिकारिदरिद्राणां कुष्ठानां परमौषधम्। बालानां चैव सर्वेषां ग्रहरक्षो निवारणं पठते संयतो राजन् यश्रेयः परमाप्नुयात्। ससिद्धः सर्वसंकल्पः सुखमत्यन्तमश्नुते धर्मार्थिभिर्धर्मलुब्धैः सुखाय च सुखार्थिभिः। राज्याय राज्यकामैश्च पठितव्यमिदं नरैः। विद्या वहन्तु विप्राणां क्षत्रियाणां जयावहम्। पश्वा वहन्तु वैश्यानां शूद्राणां धर्मवर्धनम्। पठतां शृण्वतामेतत् भवतीति न संशयः। तच्छृणुष्व नृपश्रेष्ठ प्रयतात्मा ब्रवीमि ते। नाम्नां सहस्रं विख्यातं देवदेवस्य भास्वतः। अस्य श्रीसूर्यसहस्रनामस्तोत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप् छन्दः सविता देवता। सकलाभीष्टसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। ध्येय सदा सवितुर्मण्डलमध्यवर्ती नारायणः सरसिजासनसन्निविष्टः। केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरणमयवपुर्धृतशङ्खचक्रः। स्तोत्रम्। ॐ विश्वविद्विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः। कालाश्रयः कालकर्ता कालः कालनाशनः। महायोगी महासिद्धिर्महात्मा सुमहाबलः। प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः। भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः। शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः। वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः। प्राप्तयानः परप्राणः पूतात्मा प्रयतः प्रियः। नयः सहस्रपात् साधुर्दिव्यकुण्डलमण्डितः। अव्यङ्गधारी धीरात्मा सविता वायुवाहनः। समाहितमतिर्दाता विधाता कृतमङ्गलः। कपर्दी कल्पपाद् रुद्रः सुमना धर्मवत्सलः। समायुक्तो विमुक्तात्मा कृतात्मा कृतिनां वरः। अविचिन्त्य वपुश्रेष्ठो महायोगी महेश्वरः। कान्तः कामारिरादित्यो नियतात्मा निराकुलः। कामः कारुणिकः करता कमलाकरबोधनः। सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः। संजीवनो जीवनाथो जयो जीवो जगत्पतिः। अयुक्तो विश्वनिलयः संविभागी वृषध्वजः। वृषाकपिः कल्पकर्ता कल्पान्तकरणो रविः। एकचक्ररथो मौनी सुरथो रथिनां वरः।
सक्रोधनो रश्मिमाली तेजो राशिर्विभावसुः दिव्यकृद्दिनकृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिव्याकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेताः परावरः परापरज्ञस्तरणी रंशुमाली मनोहरः प्राज्ञः प्राज्ञपतिः सूर्यः सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधिराशुगः पतंगः पतगस्थाणुर्विहंगो विहगोवरः हर्यश्वो हरिताश्वश्च हरिदश्वो जगत्प्रियः त्र्यंबकः सर्वदमनो भावितात्माभिषग्वरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वह्निस्तपनः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विविधाम्बरभूषणः खगः प्रतरदनो धन्यो हयोगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो वसुप्रदः कामचारी महामायो मोहोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्यः कुण्डली कवचीरथी हिरण्यरेता सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमानमरः श्रेष्ठो रोचिष्णुः पाकशासनः समुद्रो धनदो धाता मान्धाता कश्मलापः तमोघ्नोध्वान्तः वह्निर्होतान्तः करुणो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमतांवरः नित्योदितो नित्यरथः सुरेशः सुरपूजितः अजितो विजितो जेता जंगमस्थावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रदः पर्जन्योऽग्निस्थितिस्थेयस्थविरोध निरञ्जनः प्रद्योतनो रथारूढः सर्वलोकप्रकाशकः ध्रुवो मेषी महावीर्यो हंसः संसारतारकः सृष्टिकर्ता क्रियाहेतुर्मार्तण्डो मरुतां पतिः मरुत्वान् दहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथः कृतकृत्यः सुलोचनः विवस्वान् भानुमान् कार्यः कारणस्तेजसान्निधिः असंगगामी तिग्मांशुर्घरमांशुर्दीप्तदीधितिः सहस्रदीधितिर्बध्नः सहस्रांशुर्दिवाकरः गभस्तिमान् दिधितिमान् स्रग्वी मणिकुलद्युतिः भास्करसुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतिर्बहुज्ञो वचसां पतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानूर्जितो धीमा नामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापी तापनो विश्वतापनः कार्तस्वरो ऋषिकेशः पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारः स्थितिमान् केतुमान्नभः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो घृणिर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्त गतिश्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतस्तोत्रम् स्तुतिहेतुः प्रभाकरः
सहस्रकर आयुष्मान नरोगद सुखद सुखी व्याधिहा सुखद सौख्यम कल्याणं कलतांवरः आरोग्य कारणं सिद्धिर रुद्धिर वृद्धिर बृहस्पतिः हिरण्यरेता आरोग्यम विद्वान ब्रध्नो बुधो महान प्राणवान धृतिमान घर्मो घर्मकर्ता रुचिप्रदः सर्वप्रिय सर्वसह सर्व शत्रुविनाशनः प्रांशुर्विद्योतनोद्योतः सहस्र किरणः कृति केयूरी भूषणोद्भासी भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खग सत्तमः सर्वद्योतोख भवद्योतः सर्वद्युति करोमतः कल्याणः कल्याणकरः कल्यः कल्यकरः कविः कल्याणकृत् कल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयनः सुवरचा वर्चसोज्ज्वलः वर्चस्वी वर्चवसामीशस्त्रैलोक्येशो वशानुगः तेजस्वी सुयशा वर्ष्मि वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगशीघ्रतिराशुगो गतिमान् खगः गोपतिर्ग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्वानसुरान्तकः रक्षो घुनो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिख्य विशेषकः शिष्टाचार शुभाचारः स्वचाराचार तत्परः मंदारो माठरो वेणुः क्षुधापः क्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदबृद्वेदपारगः क्रियावानसितो जिष्णुर्वरीयांशुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारोऽक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अंधकारापः श्रेष्ठो युगावर्तो युगाधिकृत अप्रमेयः सदा योगी निरहंकार ईश्वरः शुभप्रद शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धिदो नलः बलभृद्बलदो बन्धुर्मतिमान् बलिनां वरः अनंगो नागराजेन्द्रः पद्मयोनिर्गणेश्वरः संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनिः प्रभावानमरः प्रभुः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पीतवासाः कृष्णवासाः दिग्वासास्त्विन्द्रियातिगः अतीन्द्रियोऽनेकरूपस्कन्दः परपुरञ्जयः शक्तिमान् जलधृग्भास्वान् मोक्षहेतुरयो निजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः मङ्गल्यकर्ता तरणिर्वेगवान् कश्मलापहः स्पष्टाक्षरो महामन्त्रो विशाखो यचनप्रियः विश्वकर्मा महाशक्तिर्द्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविदिताशयः प्रभाकरो जितिर्पुः सुजनोरुणः सारथिः कुनाशी सुरतस्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डलः
भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारुचरितः श्रीकृष्णः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली पूतात्मा प्रणतार्तिः अकिंचनः सतामीशो निर्गुणो गुणवान् शुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशुः क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेताः प्रतितः प्रयतात्मा स्थिरात्मकः शतबिन्दुः शतमुखो गरिया ननलप्रभः धीरो महत्तरो विप्रः पुराण पुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतिदः स्थितः अनिर्देश वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिनिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालुः सूक्ष्मधीः क्षान्तिः क्षेमस्थितिप्रियः भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराह प्रियकृत् दाता भोक्ता भयप्रदः चक्रवर्ती धृतिकरः सम्पूर्णोऽथ महेश्वरः चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशनः विचित्ररथ एकाकी सप्तसप्तिः परापरः सर्वोदधिस्थितिकरः स्थितिस्थेयस्थितिप्रियः निष्कलः पुष्कलो विभुर्वसुमान् वासवप्रियः पशुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवांस्तत्त्वमोङ्कारस्त्रिषु संस्थितः संकल्पयो निर्दिनकृद्भगवान् कारणापहः नीलकण्ठो धनाध्यक्षश्चतुर्वेदप्रियं वदः वषट्कारोद्गाता होता स्वाहाकारो हुताकृतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः सन्देहनाशनो वायुर्ध्वनि सुरनमस्कृतः विग्रही विमलो विन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युत् विद्यावान् विदितो बली घर्मदो हिमदो हासः कृष्णवर्त्मा सुताजितः सावित्री भावितो राजा विश्वामित्रो घृणिर्विराट् सप्तार्चिः सप्ततुर्गः सप्तलोकनमस्कृतः सम्पूर्णोऽथ जगन्नाथः सुमनः शोभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः सप्तिमान् सप्तमी प्रियः सुमेधा मेधिको मेध्यो मेधावी मधुसूदनः अंगिरः पतिकालज्ञो धूमकेतुः सुकेतनः सुखी सुखप्रदः सौख्यः कान्तिः कान्तिप्रियो मुनिः संतापनः संतपन आतपस्तपसाम्पतिः उमापतिः सहस्रांशुः प्रियकारी प्रियङ्करः प्रीतिर्विमन्युरम्भोत्थः खजनो जगदाम्पतिः जगत्पिता प्रीतमना सर्वखरवो गुहोचलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयश्रेयस्करो ज्यायान् महानुत्तम उद्भवः उत्तमो मेरुमेयोऽथ धरणो धरणीधरः धराध्यक्षो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथगतिस्तरुणस्तनितो नलः उत्तरोऽनुत्तरस्तापी अवाक्पति रपाम्पतिः पुण्यसंकीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वरभानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत व्याधिप्रणाशनः क्षेमः शूरः सर्वजितांवरः एकरथो रथाधीशः पिता शनैश्चरस्य हि वैवस्वतो गुरुर्मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहार संचारी प्रद्योतो द्योतितानलः संतापहृत्परो मंत्रो मंत्रमूर्तिर्महाबलः
श्रेष्ठात्मा सुप्रिय शंभुर्मरुतामीश्वरेश्वरः संसारगति विच्छेत्ता संसारार्णवतारकः सप्तजिह्वः सहस्रार्ची रत्नगर्भोपराजितः धर्मकेतुरमेयात्मा धर्माधर्मवरप्रदः लोकसाक्षी लोकगुरुर्लोकेशश्चण्डवाहनः धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धरः पिनाकधृङ्महोत्साहो महामायो महाशनः वीरशक्तिमतां श्रेष्ठः सर्वशस्त्रभृतांवरः ज्ञानगम्यो दुराराध्यो लोहितांगो विवर्धनः खगोन्धो धर्मदो नित्यो धर्मकृच्चित्रविक्रमः भगवानात्मवान् मन्त्रस्त्रियक्षरो नीललोहितः एकोनेकस्त्रयी कालः सविता समितिञ्जयः शार्ङ्गधन्वानलो भीमः सर्वप्रहरणायुधः सुकर्मा परमेष्ठी च नाकपाली दिवि स्थितः वदान्यो वासुकिर्वैद्य आत्रेयोऽथ पराक्रमः द्वापरः परमोदारः परमो ब्रह्मचर्यवान् उदीच्य वेशो मुकुटी पद्महस्तो हिमांशुभृत सितः प्रसन्नवदनः पद्मोदरनिभाननः सायं दिवा दिव्यवपुरनिर्देश्यो महालयः महारथो महानीश शेषः सत्त्वरजस्तमः धृतातपत्रप्रतिमो विमर्षी निर्णयस्थितः अहिंसकः शुद्धमती रद्वितीयो विवर्धनः सर्वदो धनदो मोक्षो विहारी बहुदायकः चारुरात्रिहरो नाथो भगवान् सर्वगोव्ययः मनोहर वपुशुभ्र शोभन सुप्रभावनः सुप्रभाव सुप्रताप सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रिय शब्दकरो ग्रहेशस्तिमिरापहः संहिकेय रिपुर्देवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा अनादिरूपो दितिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपो विस्तीर्णो महाविस्तीर्णमण्डलः एकचक्ररथस्वर्णरथस्वर्णशरीरधृक् निरालम्बो गगनगो धर्मकर्मप्रभावकृत धर्मात्मा कर्मणां साक्षी प्रत्यक्षपरमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधारभूतो रतिमांस्तथा च धनधान्यकृत पापसन्तापहर्ता च मनोवाञ्छितदायकः रोगहर्ता राज्यदायी रमणीयगुणोनृणी कालत्रयानन्तरूपो मुनिवृन्दनमस्कृतः सन्ध्यारागकरः सिद्धः सन्ध्यावन्दन वन्दितः साम्राज्यदाननिरतः समाराधन तोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्ता भगवान् प्रमेयपराक्रमः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः मनुस्वामी मनुपतिर्मान्यो मन्वन्तराधिपः फलश्रुतिः एतत्ते सर्वमाख्यातं यन्मां त्वं परिपृच्छसि नाम्नां सहस्रं सवितुः पाराशर्यो यदाहमे धन्यै यशस्यमायुष्यं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानोर्नामानुकीर्तनात् यस्त्विदं शृणुयान्नित्यं पठेद्वा प्रयतो नरः अक्षय्यं सुखमन्नाद्यं भवेत्तस्योपसाधितं नृपाग्निस्तस्करभयं व्याधितो न भयं भवेत् विजयी च भवेन्नित्यम् आश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् ससुखी प्रियदर्शनः जीवेद्वर्षशतायुश्च सर्वव्याधिविवर्जितः
नाम्नां सहस्रमिदमंशमतः पठेद्यः प्रातः शुचिर्नियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगा भूता सुपर्णमिव सर्वमहोरगेन्द्राः भूता सुपर्णमिव सर्वमहोरगेन्द्राः इति श्रीभविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनामस्तोत्रं सम्पूर्णम्। ॐ रवये नमः। ॐ रवये नमः। ॐ रवये नमः।